Close your eyes and erect your backbone. Sit in the proper posture. अथ ब्रह्मयज्ञः ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अथ आचमन्त्रः ॐ शन्नो देवी रभिष्टय आपो भवन्तु पीतये शय्योरभिस्रवन्तु नः अथेन्द्रियस्पर्शमन्त्राः ॐ वाक् वाक् ॐ प्राणः प्राणः ॐ चक्षुश्चक्षुः ॐ श्रोत्रं श्रोत्रम् ॐ नाभिः ॐ हृदयम् ॐ कण्ठः ॐ शिरः ॐ बाहुभ्यां यशोबलम् ॐ करतलकरपृष्ठे अधीश्वर महाजनवन्ता ॐ भूर्भुवः ॐ भूर्भुवः शिरसि ॐ भुवः भुनातु नेत्रयोः ॐ स्वः भुनातु कंठे ॐ महाभुनातु हृदये ॐ जनाभुनातु नाभ्याम् ॐ करभुनातु पादयोः ॐ सत्यं भुनातु पुनः शिरसि ॐ
ब्रह्म पुनातु सर्वत्र अथ प्राणायाम मंत्राः ओम भूः ओम भुवः ओम स्वः ओम महः ओम जनः ओम तपः ओम सत्यम् अथाघमर्षण मंत्राः ओम ऋतं च सत्यं च पीतात्तपसो ध्ययायत ततो रात्र्यजायत ततः समुद्रो अर्णवः ॐ समुद्रा दर्णवादधी संवत्सरो अजायत अहोरात्राणि विदधद्विश्वस्य मिषतो वशी ॐ सूर्याचन्द्रमसो चन्द्रमसो धाता यथा पूर्वम् अकल्पयत् दिवं च पृथिवीं च ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये शय्योरभिष्टवन्तु नः अथ मनसा परिक्रममन्त्राः ॐ प्राचीद अग्निरधिपति रसितो रक्षितादित्या ईशवः तेभ्यो नमो अधिपतिभ्यो नमो रक्षितेभ्यो नमो ईशभ्यो नमः एभ्यो अस्तु योऽस्मान् द्वेष्टियं वयं द्विष्मस्तम्भो जम्भे दद्मः
दद्मः ॐ दक्षिणादिगिन्द्रो अधिपतिस्थिरश्चि राजीरक्षिता पितर इषवः तेभ्यो नमो अधिपतिभ्यो नमो रक्षितृभ्यो नमः ईशुभ्यो नमः येभ्यो अस्तु योऽस्मान् द्वेष्टियं वयं विश्मस्तं वो जम्भे दद्मः ॐ प्रतीचि दिग्वरुणो अधिपतिः प्रदातो सिद्धिर्